अत्र यदा उपनिषत्सन्दर्भः यदा पठितः तत्र अन्तिमं वाक्यं त्यक्तं मया तत् न त्यक्तव्यमासीत्। इतः परं मास्तु इति एवम् अन्तिमवाक्यं त्यक्तं तदपि अपेक्षिते अत्र, अतः तत् पठामि। इदम् उपासनं विधाय आचार्यस्तु ते गतिं वक्ता इति खलु, अन्यत् सर्वम् अग्निभिरेव उपदिश्य वदिष्यति इति उक्त्वा समापितमस्ति। आचार्यश्च इदानीं य एषो अक्षिणिपुरुषो दृश्यते इत्यनेन उपासनम् उक्तवान्। अत एव पश्यतु, यदि आचार्येण उच्यमानम् उपासनम् अन्यदेव स्यात्, अग्निना ब्रह्मोपासनम् उक्तम्, अग्निसम्बन्धी उपासनं च उक्तं, प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इत्यत्र ब्रह्मोपासनम् उक्तं, तन्निर्णेतव्यमादौ। यदा निर्णीयते तर्हि आचार्यस्तु ते गतिं वक्ता, तर्हि गतिरेव इदानीं, गतिर्नाम फलप्राप्तिद्वारमार्गः, फलप्राप्तिमार्गः। तर्हि आचार्येण यदि अन्यदुपासनं विधीयते, आचार्यः समागतः सः पुनः उपासनान्तरं विधत्ते इति यदि स्वीक्रियते तर्हि पूर्वोक्त सन्दर्भेण विरोधो भविष्यति। आचार्यस्तु ते गतिं वक्ता इत्यनेन विरोधो भविष्यति। इत्युक्ते गतिं वक्ता इत्यनेन गतिमात्रस्य वक्ता इति अर्थः प्रतीयते इति स्वीकृत्य वक्तव्यमिदं। तथा च अन्ततो गत्वा किं कर्तव्यम् इत्युक्ते, तत्र यद् आत्मविद्या या उक्ता ब्रह्मविद्या सा एव इदानीम् आचार्येण य एषो अक्षिणिपुरुषो दृश्यते इत्यनेन उपदिष्टा, न तु उपासनान्तरमिदं। तस्मात् इदमपि ब्रह्मोपासनमेव इति निर्णयो भविष्यति इति। अस्तु, गतिः कुत्र उक्ता इति वक्तव्यं खलु, गतिः नोक्ता, तदेव अन्तिमवाक्यं, गतिवर्णनार्थमेव अन्तिमवाक्यम्, अतः तदवश्यं पठनीयम्। इदानीम् उपासनविधानानन्तरम् एष एव वामनीः भामनीः एतत् सर्वम् उपास्य गुणान् उक्त्वा इदानीं गतिरुच्यते। अथ यदु चैवास्मिन् छव्यं कुर्वन्ति यदि च न अर्चिषमेव अभिसम्भवन्ति, अर्चिषो अहः अह्नः आपूर्यमाणपक्षम् आपूर्यमाणपक्षात् षडुदङ् एति मासाङ् तस्मात् मासेभ्यः संवत्सराङ् संवत्सराद् आदित्यम् आदित्यात् चन्द्रमसं चन्द्रमसो विद्युतं तत्पुरुषः अमानवः स एनान् ब्रह्म गमयत्येष देवपथो ब्रह्मपथः एतेन प्रतिपद्यमानाः इमं मानवमावर्तं नावर्तन्ते नावर्तन्ते। इदं प्रसिद्धं वाक्यम्। अयं किं भवति, अत्र वर्ण्यमानः इदमेव ब्रह्मलोकगतिः इत्युच्यते। देवयानः पन्थाः किं षण्मासा उत्तरायणम् इति तत्र किमस्ति, न गतिद्वयम् उच्यते खलु, उत्तरायणं दक्षिणायनं। प्रश्नोपि गीतायामपि अस्ति। तत्र उच्यमान उत्तरायणगतिः इति या उक्ता सा एव इयम् अत्र उच्यमाना। अथ यदु चैव अस्मिन् छव्यं कुर्वन्ति यदि च न अर्चिषम् अभिसम्भवन्ति, अर्चिषम् अभिसम्भवन्ति, अर्चिषः अहः अह्नः आपूर्यमाणपक्षम् आपूर्यमाणपक्षात् इदं सर्वं किम्, अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् इत्यादि तदेव। अस्तु, अत्र उच्यमानाः एते पदार्थाः भवन्ति किल, अर्चिः अहः आपूर्यमाणपक्षः मासः संवत्सरः चन्द्रमा, एतत् सर्वं किम् इत्युक्ते देवताविशेषाः, अभिमानिदेवताविशेषाः उच्यन्ते। केवलं मासः संवत्सरः इति केवलं वाच्यार्थो न, तत्तदभिमानिन्यः देवताः भवन्ति। ताः देवताः इमं लोकान्तरं नयन्ति इत्येव अभिप्रायः इति अन्यत्र निर्णयकृतः अस्ति। तर्हि गतिवर्णनम् अस्ति तत्र। कस्य उपासनस्य गतिवर्णनम् इत्युक्ते इदं
ब्रह्मोपासनस्यैव गतिवर्णनम् इति निर्णेतव्यं। तत् कथं ज्ञायते इत्युक्ते ब्रह्मलोकगतिः उत्सर्गतः ब्रह्मोपासनस्यैव फलं। क्रममुक्त्यर्थं ब्रह्मलोकं प्रति प्रजापतिलोकं प्रति इत्यर्थः। तत्र गमनं परब्रह्मोपासनस्य फलम् इति उत्सर्गः वर्तते। असति वचने इदम् अन्यस्य उपासनस्य फलम् इति वक्तुं न शक्यते। यदि कुत्रचित् वचनं वर्तते तत्र पञ्चाग्निविद्या इति अस्ति। पञ्चाग्निविद्या ब्रह्मोपासनं न, परन्तु तत्र तस्मिन् प्रकरणे ब्रह्मलोकगतिः उक्ता इति कृत्वा पञ्चाग्निविद्यायाः अपि ब्रह्मलोकगतिः फलम् इति स्वीक्रियते तत्र उक्तत्वात्। यदि नोक्तं तर्हि उत्सर्गतः अयं नियमः अस्ति, ब्रह्मोपासनस्यैव ब्रह्मलोकगतिः फलम् इति। कस्य कर्मफलं नास्ति, कुत्रापि नास्ति। केवलकर्मणः फलं न भवति। केवलकर्मणः स्वर्गादिलोक एव फलं, ब्रह्मलोकः केवलकर्मणः फलम् इति नोच्यते। उपासनसहितस्यैव तत् फलम् इत्युच्यते। तत्र कश्चन विशेषः, कुत्रचित् सन्ध्यावन्दनस्य अर्थवादेषु ब्रह्मलोकफलं श्रूयते। तत् किञ्चित् विशिष्टसन्ध्यावन्दनस्य केवलम् अर्थवादः इति मास्तु, अत एव सन्ध्योपासनम् उपासनमेव इति स्वीक्रियते इति। तत्र ऐक्यचिन्तनमपि अस्ति, तदेव तत्र प्रधानम् इति इत्यादि निर्णयः कर्तव्यः। सन्ध्योपासनकर्मणि ऐक्यचिन्तनमेव प्रधानम् इति, तर्हि तस्य उपासनत्वं स्वीकृत्य वक्तव्यम् इत्यादि विचारः अस्ति। अत्र विचारः वर्तते इति न, अन्यत्र अस्ति। एवञ्च इदं जातम्। एवञ्च गतिकथनम्। आचार्यस्तु ते गतिं वक्ता इत्युक्तं खलु, इदानीं गतिः उक्ता अस्ति। इदस्य कः अर्थः? अथ यदु चैव अस्मिन् शव्यं कुर्वन्ति, अस्मिन् छव्यं कुर्वन्ति। शव्यं नाम शवकर्म, उत्तरकर्म कुर्वन्ति यदि च न इत्युक्ते अस्य उपासकस्य पुत्राः शव्यं कुर्वन्ति वा न वा कुर्वन्ति, अयं तु तस्मिन् मार्गे गमिष्यत्येव इति। अथ यदु चैवास्मिन् छव्यं पश्यन्तु, वाक्यं पश्यतु। यदु चैवास्मिन् छव्यं कुर्वन्ति यदि च न अर्चिषमेव अभिसम्भवन्ति। अर्चिषः अयं तु देवयानमार्गं प्राप्नोत्येव इति वदति। अत्रापि कश्चन विशेषः भाष्ये अस्ति, अनन्तरं पश्यन्तु। एवञ्च इदमपि वाक्यं पठनीयमासीत्, तद् मया केनापि कारणेन एवम् अश्रद्धया त्यक्तम्, अतः तद् पठितम्। इदानीम् अधिकरणं पूरयामः। सुखविशिष्टाभिधानादेव च सूत्रम्। अपि च नैवात्र विवदितव्यं किं ब्रह्म अस्मिन् वाक्ये अभिधीयते न वा इति। अस्मिन् वाक्ये ब्रह्म अभिधीयते न वा इति न विवदितव्यं। कुतः? पूर्वं अग्निभिः एकम् उपासनम् उक्त्वा इदानीं मया उक्तरीत्या आचार्यस्तु उपासनान्तरं वक्ष्यति इति नोक्तम्। अतः अग्निभिरुक्तम् उपासनं ब्रह्मोपासनम् इति निर्णीयते चेत् इदमपि ब्रह्मोपासनमेव इति निर्णेतुं शक्यते। सुखविशिष्टाभिधानादेव च ब्रह्मत्वं सिद्धम्। तत् किं सुखविशिष्टाभिधानम् इत्युक्ते इदमेव वाक्यं, प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इति। तत्र कम् इति पदस्य सुखम् इत्यर्थः, खम् इति पदस्य आकाशम् इत्यर्थः। तत्र कं ब्रह्म खं ब्रह्म इति उपासनं उक्तमस्ति। कं शब्देन सुखमुच्यते। तर्हि सुखविशिष्टाभिधानं नाम सुखवाचकपदेन विशेषणं निर्दिश्य एकम् उपासनं विहितमस्ति, तस्मात् इत्यर्थः। कं ब्रह्म खं ब्रह्म इत्यस्मिन् वाक्ये सुखवाचकपदं विशेषणपदत्वेन आदाय यदभिहितं तदेव अत्र अभिधीयते। पश्यतु, सुखविशिष्टं हि ब्रह्म यद्वाक्योपक्रमे प्रक्रान्तं प्राणो ब्रह्म खं ब्रह्म खं ब्रह्म इति। सुखविशिष्टम् इत्यस्य नीलविशिष्टो घटः इतिवत् तथा अभिप्रायो मास्तु। सुखं व्यावर्तकत्वेन सुखवाचकपदं व्यावर्तकपदत्वेन आदाय अथवा सुखं व्यावर्तकत्वेन आदाय
किञ्चित् उपासनं विहितमस्ति। अत्र कः विषयः इति प्रथमतः वदामि। कं ब्रह्म खं ब्रह्म इति ब्रह्मणः विशेषणद्वयं। कम् इति पदेन सुखम् उच्यते, तर्हि सुखत्वं विशेषणम्, आकाशत्वं, खत्वं कत्वं, कत्वं नाम सुखत्वं, खत्वं नाम आकाशत्वं। तत्र किमर्थम् उच्यते इत्युक्ते अनवच्छिन्न आनन्दस्वरूपं ब्रह्म इति लाभाय। आकाशपदं गौणम्, अनवच्छिन्नत्वसूचनाय प्रयुक्तं। तदनुपादाने कं ब्रह्म इत्येतावन्मात्रोक्तौ कम् इति विषयसुखं विवक्षितम् इति स्यात्। अतः खं ब्रह्म इत्युक्तम् दलकृत्यमस्ति। तर्हि खम् इति पदेन आकाशः उच्यते। आकाशश्च निरवच्छिन्नत्वेन विवक्षितः, आकाशत्वेन विवक्षितो न, निरवच्छिन्नत्वेन विवक्षितः। एवञ्च निरवच्छिन्नत्वरूपं विशेषणं समर्प्य वैषयिकसुखवारणाय खं ब्रह्म इत्युक्तम्। एवम् अनन्तं सुखं, निरवच्छिन्नं सुखं, विषयाद्यपरिच्छिन्नं सुखं, नित्यं सुखम् एवं लभ्यते। खं ब्रह्म इत्येतावन्मात्रोक्तौ अचेतनत्वप्रतीतिः स्यात्। अपरिच्छिन्नं किञ्चित् अचेतनं वस्तु अथवा आनन्दभिन्नम् इति स्यात्। अतः आनन्दत्वसूचनाय कं ब्रह्म इत्युक्तम् इति। तत्रापि ब्रह्मपदद्वयं किमर्थम् इत्युक्ते प्रत्येकं तत्र आनन्दत्वेन अपरिच्छिन्नत्वेन च चिन्तनीयम् इति विशिष्य प्रत्येकं चिन्तनार्थं, अन्यथा केवलं व्यावृत्त्यर्थमिति न। केवलं यदि व्यावर्तनमात्रं विवक्षितं स्यात् तर्हि कं खं ब्रह्म इति पर्याप्तमासीत्। कं ब्रह्म खं ब्रह्म इति पृथक् विशिष्य ब्रह्मपदोपादान अनुपपत्त्या नाम व्यर्थतापरिहाराय विशिष्य ध्यातव्यम् इति अर्थः, अधिकार्थः स्वीक्रियते। एवञ्च ब्रह्मणि आनन्दत्वम् आकाशत्वम्, आकाशत्वम् इत्युक्ते अपरिच्छिन्नत्वम्, आकाशत्वेन रूपेण अत्र प्रयोगो नास्ति, अपरिच्छिन्नत्वेन प्रयोगः इति। अपरिच्छिन्नत्वं च प्रत्येकं ध्यातव्यम्। एवञ्च अपरिच्छिन्न आनन्दरूपेण ब्रह्मणः अत्र उपासनं विवक्षितम् इति एतावता स्थिरं जातम्। इदमेव अत्र उच्यते। सुखविशिष्टं हि ब्रह्म यद्वाक्योपक्रमे प्रक्रान्तं प्राणो ब्रह्म खं ब्रह्म इति तदेव इह अभिहितं प्रकृतपरिग्रहस्य न्याय्यत्वात् आचार्यस्तुते गतिं वक्ता इति च गतिमात्राभिधानप्रतिज्ञानात्। आचार्यस्तुते गतिं वक्ता, तर्हि गतिमात्रम् आचार्यो वक्ष्यति। भवदुक्तरीत्या यद्यत्र प्रतिबिम्बोपासनं विधीयते तर्हि प्रतिबिम्बोपासनं नूतनं जातं, तर्हि अग्नीनां वाक्यं विरुद्धं जातं, यतः गतिमात्रं नोच्यते अधिकमुच्यते इति कृत्वा। अतः गतिमात्राभिधानप्रतिज्ञानात् कथं पुनर्वाक्योपक्रमे सुखविशिष्टं ब्रह्म विज्ञायते इति उच्यते। प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इत्येवम् इत्येतत् अग्नीनां वचनं श्रुत्वा उपकोसलः उवाच। पठनमात्रेण अवगम्यते। अहं शनैः पठामि, सर्वं बुद्धिस्थं वर्तते चेत् पठनमात्रेण इदम् अवगम्यते। प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इत्येतद् अग्नीनां वचनं श्रुत्वा उपकोसलः उवाच। उपकोसलः शिष्यः, सः उवाच विजानाम्यहं यत् प्राणो ब्रह्म कं च तु खं च न विजानामि। कं च खं च तु कं खम् इति किमर्थम् उक्तम् इति न विजानामि इति। तत्र इदं प्रतिवचनं यद्वावकं तदेव खं यदेव खं तदेव कम् इति। अनेन किं जातम् इत्युक्ते कम् इत्यनेन यदुक्तं यद्विशेष्यं व्यावर्त्यते तदेव विशेष्यं खम् इत्यनेनापि व्यावर्त्यते। एवञ्च वस्तु एकमेव इति लभ्यते खलु। यदेव कं तदेव खम् इत्यनेन कम् इति यस्य विशेषणम् उक्तं तस्यैव खम् इत्यपि उक्तं। दण्डी कुण्डली देवदत्तः, कः दण्डी कः कुण्डली, यः एव दण्डी स एव कुण्डली इतिवत् एकमेव विशेष्यम् उभाभ्यां व्यावर्त्यते इति लभ्यते खलु। तदेव तर्हि अयं कं शब्दार्थं खं शब्दार्थं च अजानानः पृच्छति इति न। किमर्थमिदम् उक्तम् इति शङ्कायां पृच्छति। तदा एकस्यैव विशेष्यस्य व्यावृत्त्यर्थम् उक्तम् इति समाधानं च अनेन अवगतं। तत्र खशब्दः
खशब्दः भूताकाशे निरूढो लोके खशब्दः इति सम्यक् खम् इति खलु खशब्दः इति वक्तव्यं समासे कृते एवं घटशब्दः इति खलु उच्यते घटशब्दः इति उच्यते वा अतः इत्युक्ते खम् शब्दः इति योजयितुं शक्यते खम् इति अनुकरणम् इति स्वीकर्तव्यम् अत्यन्तम् अनुपपन्नम् इति न खम् शब्दः इति भाष्यं पाठश्चेत् खम् इति अनुकरणं श्रुतेरनुकरणम् इति स्वीक्रियते चेत् तथैव अनुकर्तव्यं खलु अनुकरणशब्दस्य अनुकार्यशब्द एव अर्थः तथा योजनीयम् अथवा खशब्दः इति उच्यतां क्लेशः नास्ति भूताकाशे निरूढो लोके यदि च विशेषणत्वेन कं शब्दः सुखवाची नोपादीयेत तदा तथा सति केवले भूताकाशे ब्रह्मशब्दः नामादिष्विव प्रतीकाभिप्रायेण प्रयुक्तः इति प्रतीतिः स्यात् अवगतं वा यदि सुखम् अत्र विशेषणत्वेन नोक्तं स्यात् सुखवाची कं शब्दः अत्र नोपादीयेत कं शब्दः अथवा कशब्दः तत्र शोध्यते चेत् तत्रापि शोधनीयं कशब्दः नो चेत् उभयत्र शोधनं मास्तु कम् इति विशेषणं यदि न दीयेत तर्हि किं स्यात् नाम ब्रह्मेत्युपासीत इति वत् भूताकाशे ब्रह्मदृष्टिः कर्तव्या इति प्रतीतिः स्यात् यतः खशब्दः लोके भूताकाशप्रतया प्रसिद्धः इति कृत्वा भूताकाशे ब्रह्मदृष्टिः अत्र विधीयते इति प्रतीतिः स्यात् तर्हि इदं ब्रह्मोपासनं न स्यात् भूताकाशस्य ब्रह्मत्वेन उपासनं स्यात् प्रतीकोपासनं चेत् किं भवति भूताकाशस्य ब्रह्मत्वेन उपासनम् इदं न ब्रह्मोपासनं भूताकाशस्य उपासनम् इति स्यात् अतः तथा न विवक्षितम् इति सूचनाय भासते अवश्यम् उपासना नाम सा एव तत्र उपासना यदि विष्णुचिन्तनमेव तत्र भवतः विष्णुरेव प्रतीयते चेत् तत् प्रतीकोपासनं न इति उच्यताम् किं प्रतीयते इति तु प्रतीत्यनुसारेणैव निर्णेतव्यं यदि विष्णुत्वेन सालग्रामः प्रतीयते सालग्रामधर्मितावच्छेदकं सालग्रामत्वं च प्रतीयते चेत् तत् प्रतीकोपासनमेव किञ्चिदनन्तरं सालग्रामत्वेन सः न प्रतीयते चेत् त्यज्यतां प्रतीकोपासनं न भवति यदा तस्यां दशायां तस्य प्रतीकोपासनम् इति व्यवहारः तावदेव इदानीं सालग्रामो न जायते चेत् तत् प्रतीकोपासनं न मास्तु पश्यतु लोके किं भवति तत् सालग्रामे विष्णुध्यानं प्रतीकोपासनम् इत्येव वक्तव्यम् इति अस्माकं कोऽपि आग्रहो नास्ति उदाहरणत्वेन उच्यते तावदेव तत् सालग्रामत्वप्रतीतिः यदि अनुवर्तते उपासकस्य यावत्पर्यन्तम् अनुवर्तते तावत्पर्यन्तं तत् प्रतीकोपासनम् इत्येव वक्तव्यं सालग्रामे विष्णुचिन्तनम् इति यदस्ति तत् नियमेन प्रतीकोपासनमेव भवेत् इति कोऽपि नियमः अस्माकं नास्ति तथा नास्ति एवं सालग्रामत्वप्रतीतिः यावत्पर्यन्तं न गता तावत्पर्यन्तं तत् प्रतीकोपासनम् इति व्यवहर्तव्यं यदि गता तर्हि सम्पदुपासनम् इत्युच्यतां विरोधो नास्ति तावदेव परन्तु वैदिकैः वाक्यैः यत्र उपासनं विधीयते तच्च प्रतीकोपासनम् इति तात्पर्यलिङ्गेन निर्णीयते तत्र प्रतीकस्य स्वगतधर्मेण चिन्तनम् आवश्यकं सः नियमः अस्ति धर्म एवं तदेव भूताकाशे ब्रह्मदृष्टिः विधीयते इति मन्यतां तर्हि भूताकाशस्य भूताकाशत्वेन प्रतीतिः न वारणीया तदस्ति अन्यथा अदृष्टं न भवति इत्येव यतः वचनं तथा अस्ति इति कृत्वा वचनबलात् खलु अनुष्ठीयते तस्मात् अतः इदं प्रतीकोपासनम् इति निर्णीतं चेत् प्रतीकस्य विस्मरणं न कर्तव्यं सरलतया उच्यते प्रतीकं विस्मृत्य उपासनं क्रियते इत्युक्ते तत् प्रतीकोपासनं न भवति अत्र प्रतीकोपासनं किल विधीयते तदा तथा
इदानीम् अत्र तु प्रतीकोपासनं न, इदं तु कं ब्रह्म इति प्रतीकोपासनं न, अतः ब्रह्मण एव इदम् उपासनम् इति वक्तव्यम्। यदि च खं शब्दः विशेषणत्वेन नोपादीयेत लौकिकं सुखं ब्रह्म इति प्रतीतिः स्यात्। इतरेतरविशेषितौ तु कं खं शब्दौ सुखात्मकं ब्रह्म गमयतः। कं खं शब्दौ सुखात्मकं ब्रह्म गमयतः, सुखात्मकम् अपरिच्छिन्नं ब्रह्म गमयतः। सुखात्मकम् इति कथनेनैव अपरिच्छिन्नम् इति लब्धम्। यथा विषयसुखं चेत् तत् स्वरूपं नास्ति किल। सुखात्मकं ब्रह्म इत्युक्ते तत् सुखं किं, स्वरूपसुखं किल। विषयसुखं चेत् सुखात्मकम् इति नोच्यते। तस्मात् सुखात्मकं ब्रह्म इत्युक्ते अपरिच्छिन्नसुखरूपं ब्रह्म अत्र उपास्यम् इति स्पष्टं लभ्यते। तत्र द्वितीये ब्रह्मशब्दे अनुपादीयमाने कं खं ब्रह्म इत्येव उच्यमाने कं शब्दस्य विशेषणत्वेनैव उपयुक्तत्वात् सुखस्य गुणस्य आध्येयत्वं सुखस्य गुणस्य अध्येयत्वं स्यात्। अध्येयत्वं ध्येयत्वम् आध्येयत्वं न मन्य न ध्येयत्वं ध्येयत्वं न स्यात्। केवलं व्यावृत्त्यर्थम् इदम् उपात्तम् इति खलु प्रतीतिः स्यात्। मया उक्त एव विषयः। कं ब्रह्म इति ब्रह्मशब्दस्य आवृत्तिः किमर्थं। कं खं ब्रह्म इत्येव उच्यताम् इत्युक्ते केवलं व्यावृत्त्यर्थम् इदम् उक्तम् इति स्यात्। परन्तु कं ब्रह्म खं ब्रह्म इति ब्रह्मशब्द आवर्तनेन व्यर्थं सत् किं लभ्यते इत्युक्ते ब्रह्मणि कम् इत्यपि उपासितव्यं खम् इत्यपि उपासितव्यम्, उपास्यं ब्रह्मैव इति लभ्यते। एतदर्थं नाम अपरिच्छिन्नत्वेन सुखत्वेन च उपासितव्यं। ब्रह्म अपरिच्छिन्नसुखत्वेन इत्यस्तु। अपरिच्छिन्नत्वं अन्यथा ब्रह्म उपासितव्यम् इत्येव स्यात्। ध्येयत्वं न स्यात्। अपरिच्छिन्नत्वं सुखत्वं द्वयं ध्येयम् अत्र। न स्यात्, द्वयोरपि न स्यात्। उभाभ्यां विशेषणाभ्यां व्यावृत्तं यद् ब्रह्मस्वरूपं तद् ध्येयम् इत्येव स्यात्। कुतः विशेषणयोः व्यावृत्तिमात्रपरत्वात् व्यावृत्तिमात्रप्रयोजनत्वात्। अतः उच्यते अत्र ब्रह्मपदं द्विवारम् उपादीयते इत्यस्य किं प्रयोजनम् इत्युक्ते तत् केवलं व्यावृत्तिमात्रं न व्यावृत्तिमात्रप्रयोजनं न, किन्तु तस्य उपास्यत्वमपि अपेक्षते इत्येतदर्थम्। इष्टं हि सुखस्यापि गुणस्य गुणिवद्धेयत्वम् अत्र। गुणी ब्रह्म गुणि ब्रह्म तस्य ध्येयत्वं यथा तथा गुणस्यापि सुखस्यापि तन्माभूत् इति उभयोः कं खं शब्दयोः ब्रह्मशब्दशिरस्त्वं ब्रह्मशब्दः पश्चात् पठितः। शिरः इत्युक्ते पश्चात्, ब्रह्मशब्दशिरस्कत्वम् इति वद तदेव। ब्रह्म कं ब्रह्म खं ब्रह्म इति। इष्टं हि सुखस्यापि गुणस्य गुणिवध्येयत्वं तदेवं वाक्योपक्रमे सुखविशिष्टं ब्रह्म उपदिष्टं। प्रत्येकञ्च गार्हपत्यादयः अग्नयः स्वं स्वं महिमानम् उपदिश्य एता सौम्य ते अस्मद्विद्या आत्मविद्या च इत्युपसंहरन्तः पूर्वत्र ब्रह्म निर्दिष्टम् इति ज्ञापयन्ति किल। एताः अस्मद्विद्या न आत्मविद्या इत्यपि उक्तम्। आत्मविद्या च तर्हि ब्रह्मोपासनमपि अत्र उपदिष्टम् इति ते सूचयन्ति। यथा ज्ञापयन्ति आचार्यस्तु ते गतिं वक्ता इति च गतिमात्राभिधानप्रतिज्ञानम् अर्थान्तरविवक्षां वारयति। यथा पुष्करपलाशः आपो न श्लिष्यन्ते एवं विधि पापं कर्म न श्लिष्यते इति च अक्षिस्थानं पुरुषं विजानतः पापेन अनुपधानं
ब्रुवन् अक्षिस्थानस्य पुरुषस्य ब्रह्मत्वं दर्शयति। अनुपधानम् असङ्गम् असङ्गत्वम् अनुपघातं सम्यक् मया अन्यथा पठितम्। अनुपघातं पापेन अनुपघातो भवति, पापस्य संस्पर्शो न भवति इति कथनेन अनेनापि ज्ञायते इदं ब्रह्मोपासनमेव इति। ब्रह्मोपासनस्य खलु तादृशं फलं भवति, न तु अन्यस्य कस्यचित् उपासनस्य। अतः अक्षिस्थानस्य पुरुषस्य ब्रह्मत्वं दर्शयति। तस्मात् प्रकृतस्यैव ब्रह्मणः अक्षिस्थानतां संयद्वामत्वादिगुणतां च उक्त्वा अर्चिरादिकां तद्विदो गतिं वक्ष्यामि इत्युपक्रमते। य एषोक्षिणि पुरुषो दृश्यते एष आत्मेति होवाच इति विषयः जातः। तावदेव। एवञ्च ब्रह्मपरत्वं निर्णीतम्। अत्र ब्रह्मपरत्वनिर्णये कोऽपि क्लेशो नास्ति। ब्रह्मपरत्वनिर्णयः सुलभः। पूर्वपक्षः दृढो नास्ति इत्येव अस्माकं खेदो भवति। तदर्थम् इदानीं व्याख्यान्तरं द्रष्टव्यं। व्याख्यानेषु कथं पूर्वपक्षः अत्र दृढीभवति इति न्यायरक्षामण्यादिषु दृश्यते चेत् ज्ञातुं शक्यते। तत्र अहं न इदानीं न प्रविशामि। श्रुतोपनिषत्कगत्यभिधानाच्च श्रुतोपनिषत्कस्य पुरुषस्य या गतिः तादृशगतेः इह अभिधानाच्च। पश्यतु, अत्र उच्यमाना या गतिः सा कस्य गतिः? ब्रह्मलोकगतिः खलु, ब्रह्मोपासकस्य गतिः। तर्हि श्रुतोपनिषत्कः इत्युक्ते अत्र अर्थं वर्णयति। इतश्च अक्षिस्थानः पुरुषः परमेश्वरः यस्मात् श्रुतोपनिषत्कस्य श्रुतरहस्यविज्ञानस्य ब्रह्मविदः या गतिः देवयानाख्या प्रसिद्धा श्रुतौ। तत्र श्रुतरहस्यविज्ञानस्य उपनिषत्पदं रहस्यविज्ञानम् इत्यर्थे प्रयुक्तम्। एतत्तु नूतनं न। उपनिषत् इति शब्देन विद्यैव खलु उच्यते। या कापि विद्या उपनिषत् शब्देन नोच्यते, रहस्यविद्या उच्यते। तर्हि श्रुतोपनिषत्कस्य श्रुत्वा अनुष्ठित उपासनस्य पुरुषस्य, केवलं श्रुतस्य इति न, श्रुत्वा अनुष्ठितम् उपासनं येन ब्रह्मोपासनं तस्य ब्रह्मविदः। एवञ्च श्रुतोपनिषत्कस्य इति पदस्य अन्ततो गत्वा ब्रह्मविदः इत्यर्थः, ब्रह्मोपासकस्य इत्यर्थः। ब्रह्मविदः इत्यस्यापि निर्गुणब्रह्मसाक्षात्कारवतः इत्यर्थो न, किन्तु ब्रह्मोपासकस्य इत्यर्थः। ब्रह्मोपासकस्य या गतिः देवयानाख्या प्रसिद्धा श्रुतौ देवयानगतिः इत्युच्यते। ब्रह्मलोकं प्रति या गतिः अत्र उक्ता खलु, तस्य देवयानगतिः, देवयानः पन्थाः इत्यादि प्रसिद्धिरस्ति। सा प्रसिद्धा गतिः श्रुतौ। अथ उत्तरेण तपसा ब्रह्मचर्येण श्रद्धया विद्यया आत्मानमन्विष्य आदित्यमभिजयन्ते एतद्वै प्राणानाम् आयतनम् एतदमृतम् अभयम् एतत्परायणम् एतस्मान्न पुनरावर्तन्ते। प्रश्नोपनिषदि अन्यत्र अपि इयं गतिः बहुत्र वर्णिता वर्तते। स्मृतावपि अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं यत्र तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः सैव इह अक्षिपुरुषविदः अभिधीयमाना दृश्यते। अथ यदु चैवास्मिन् छव्यं कुर्वन्ति यदि न अर्चिषमेव अभिसंभवन्ति इत्युपक्रम्य आदित्यात् चन्द्रमसो विद्युतं तत्पुरुषः अमानवः स एनान् ब्रह्म गमयति एष देवपथो ब्रह्मपथः एतेन प्रतिपद्यमाना इमं मानवमावर्तं नावर्तन्ते इति। इमं मानवमावर्तम् एतेन मार्गेण गताः अस्मिन् मनुष्यलोके पुनः नागच्छन्ति। इमं मानवम् आवर्तं न आवर्तन्ते इत्युक्त्वा ब्रह्मलोकगतिः अत्र उच्यते। सा अन्यत्र ब्रह्मोपासकानां गतिः इति प्रसिद्धा। सा एव गतिः अत्रापि वर्ण्यते। अनेनापि ज्ञायते इदं ब्रह्मोपासनमेव इति। अनवस्थितेरसम्भवाच्च नेतरः यत् पुनरुक्तं
न पठितं वा तदिह विषयया प्रसिद्धया गत्या अक्षिस्थानस्य ब्रह्मत्वं निश्चीयते ब्रह्मविद् विषयया प्रसिद्धया गत्या इयं गतिः ब्रह्मविद् सम्बन्धिनी ब्रह्मविद् विषया इत्युक्ते ब्रह्मविद् सम्बन्धिनी इति प्रसिद्धा इयं गतिः ब्रह्मविदां गतिः ब्रह्मोपासकानां गतिः इत्येवं प्रसिद्धा या गतिः सा एव अत्रापि वर्ण्यते तस्मात् अत्रापि उपास्यस्य ब्रह्मत्वं निश्चीयते। अन्तिमं सूत्रम् अनवस्थितेरसम्भवाच्च नेतरः यत्पुनरुक्तं छायात्मा विज्ञानात्मा देवतात्मा वा स्यात् अक्षिस्थानः इति पूर्वपक्षं पुनः उत्थापयति। छायात्मा इत्युक्ते प्रतिबिम्बः विज्ञानात्मा इत्युक्ते जीवः देवतात्मा नाम अभिमानी देवता एतेषु मध्ये कश्चित् गृह्यताम् इत्युक्ते अत्रोच्यते न छायात्मा न छायात्मादिः इतरः इह ग्रहणमर्हति इतरः न इह उपासनवाक्ये उपास्यत्वेन प्रतिबिम्बः न गृह्यते। कः क्लेशः? तस्य ग्रहणं न युज्यते इत्यर्थः। एवं न वक्तव्यं वा? छायात्मा अत्र इतरः इतर इत्यनेन छायात्मा वा जीवो वा देवतात्मा वा इह ग्रहणं नार्हति इत्युक्ते सः न गृहीतव्यः। कस्मात्? अनवस्थितेः। अत्र प्रतिबिम्बस्य ग्रहणे किं भवति? अनवस्थितत्वं दोषो भवति। अनवस्थितः सः नियमेन अवस्थितो वा प्रतिबिम्बः? न अवस्थितो नास्ति। न तावत् छायात्मनश्चक्षुषि नित्यम् अवस्थानं सम्भवति। चक्षुषि नित्यं प्रतिबिम्बः अवस्थितो भवति इति नास्ति। यदा एव हि कश्चित् पुरुषः चक्षुरासीदति तदा चक्षुषि पुरुषच्छाया दृश्यते। चक्षुः प्रति आसीदति चक्षुः पुरस्तात् यदा पुरुषो दृश्यते इति खलु उक्तं। पुरुषः कदा दृश्यते इत्युक्ते कश्चित् पुरतः उपविष्टश्चेत् तस्य चक्षुषि मम प्रतिबिम्बो भवति इत्येव। तर्हि नियमेन पुरतः कश्चित् उपविशति वा? नास्ति। तस्मात् अयं पुरुषप्रतिबिम्बः अनवस्थितः। अपगते तस्मिन् न दृश्यते। उत्थाय गतश्चेत् ततः परं न दृश्यते। य एषोक्षिणि पुरुषः इति च श्रुतिः सन्निधानात् स्वचक्षुषि दृश्यमानं पुरुषम् उपास्यत्वेन उपदिशति इति च युक्त्यन्तरं। पश्यतु, इदानीं चक्षुषि पुरुषो दृश्यते इति यदा उच्यते तदा स्वस्य चक्षुषि इत्यर्थो ग्राह्यो वा परस्य चक्षुषि इत्यर्थः ग्राह्यो वा? उत्सर्गतः स्वस्य चक्षुषि इत्येव अर्थो ग्राह्यः। नास्ति वा? एवमेव वाक्यात् प्रतीतिः। इदं मया पूर्वमेव उक्तं। गृहं गच्छामि इत्युक्ते स्वस्य गृहं गच्छामि इत्येव प्रतीतिः। पिता आगतः इत्युक्ते अन्यस्य पिता आगतः इति प्रतीतिर्भवति वा? मम पिता इति न वक्तव्यं। तदानीं तथैव चक्षुषि पुरुषो दृश्यते स्वस्य चक्षुषि इत्येव मम बोधो भवति। अतएव तदनन्तरं पश्यामः। चक्षुषि मम चक्षुषि इत्येव प्रतीतिः। चक्षुः इत्युक्ते स्वसम्बन्धी किञ्चित् तदा तस्य बाधे सत्येव परस्य चक्षुः इति स्वीकर्तव्यम्। इदानीं पूर्वपक्षी कुतः परस्य चक्षुः इति स्वीकृतं? बाधो वर्तते इति कृत्वा एव स्वस्य चक्षुषि अपि च दृश्यते इत्युक्ते मया दृश्यते इति अपेक्षते। मदीये चक्षुषि मया न दृश्यते इति तद् बाधितम् इति कृत्वा एव परस्य चक्षुषि मया दृश्यते। कस्य? मम प्रतिबिम्बः इति रीत्या पूर्वपक्षिणा इदं वाक्यं योजनीयमस्ति। तथा च पूर्वपक्षे किं फलम् इति पृष्टे पूर्वपक्षे प्रतिबिम्बात्मा अत्र उपास्यः इति पक्षे किं कर्तव्यं स्यात् इति चेत् अत्र व्याख्याकाराः लिखन्ति कश्चित् पुरतः उपस्थापनीयः तस्य चक्षुषि मम प्रतिबिम्बः द्रष्टव्यः।
सः उपास्यः। कञ्चन पुरतः उपावेश्य तस्य चक्षुषि स्वकीयं प्रतिबिम्बम् अनुसन्धाय तस्य उपासनं कर्तव्यम् इति पूर्वपक्षे फलम्। सिद्धान्ते एतत् सर्वं न अपेक्ष्यते। अत्र ब्रह्मैव उपास्यं, ब्रह्मणश्च सर्वान्तर्यामित्वात् चक्षुषि तिष्ठन् इत्यादिना चक्षुरपि परमात्मनः अवस्थानस्य अन्तर्यामि ब्राह्मणे उक्तत्वाच्च एतत् सर्वं नावश्यकं, ब्रह्मोपासनमेव इदम् इति सिद्धान्ते योजनीयं। तावदेव। एवं पूर्वपक्षे सिद्धान्ते च फलभेदश्च वक्तुं शक्यते। इदञ्च उक्तं किल, प्रतिबिम्बात्मपूर्वपक्षे एव अत्र मुख्यः अस्मिन् अधिकरणे। विज्ञानात्मा परमात्मा इति तु मुख्यपूर्वपक्षो न, तदेव अत्र विशिष्य व्याख्याकाराः समर्थयन्ते। अत्र वाक्यार्थः कर्तव्यश्चेत् एवमेव न वक्तव्यं, पूर्वपक्षं दृढीकृत्य तदर्थं महान् विचारः प्रस्तुतः न्यायरक्षामणौ ब्रह्मविद्याभरणेपि द्रष्टुं शक्यते। तद्दृष्ट्वा उच्यते चेत् तत्र विशेषो भवति। एवञ्च किञ्च पठामः, अग्रे समापयामः। अनवस्थितेः इत्यस्य व्याख्यानं जातं। न तावत् छायात्मनश्चक्षुषि नित्यम् अवस्थानं सम्भवति। यदैव हि कश्चित् पुरुषः चक्षुरासीदति तदा चक्षुः पुरतः उपविशति तदा चक्षुषि पुरुषच्छाया दृश्यते, अपगते तस्मिन् न दृश्यते। य एषोक्षिणिपुरुषः इति च श्रुतिः सन्निधानात् स्वचक्षुषि दृश्यमानं पुरुषमुपास्यत्वेन उपदिशति खलु। तस्मादिदं तव विरुद्धं। न च उपासनाकाले छायाकरं कञ्चित् पुरुषं चक्षुस्समीपे सन्निधाप्य उपास्ते इति युक्तं कल्पयितुं क्लिष्टकल्पना खलु इयम्। एवं न कल्पयितुं कल्पनागौरवं भवति। न शक्यते इत्युक्ते न शक्यते इति न। एतत्तु सुखकरी कल्पना इयं नास्ति। कञ्चन पुरुषं पुरस्तात् उपावेश्य तस्य कार्यान्तरं नास्ति वा? अस्य शिष्यः भवेत् तावदेव, अन्यः कोऽपि न स्यात् इति कल्पनं न सुखकरम्। अतः न युक्तम् इत्युक्तं, न उचितम् इत्यर्थः। अस्यैव शरीरस्य नाशमन्वेष नश्यति इति श्रुतिः छायात्मनः अपि अनवस्थितत्वं दर्शयति। पश्यतु, छायात्मा सर्वथा अनवस्थितः। अस्य शरीरस्य नाशम् एषः नश्यति इति अन्यत्र छान्दोग्ये एव अग्रे अस्ति। अष्टमाध्याये नारदः आगच्छति सनत्कुमारं प्रति विचारः, तत्र आगच्छति इदं वाक्यं। प्रायेण पश्यन्तु, यदा वयं तत्तत् सन्दर्भं सन्दर्भो विचार्यते तदानीं तं सन्दर्भं पठामश्चेत् प्रायेण छान्दोग्यबृहदारण्यकयोः सङ्कलनं भवति। प्रायेण इत्येव, इतोपि मध्ये किञ्चित् त्यक्तं भवति, तत् कालान्तरे स्वयमेव द्रष्टव्यं। परन्तु उपनिषत् कथं द्रष्टव्या इत्यत्र काचन व्युत्पत्तिर्भवति। इदमपि एतादृश अधिकरणानां तदपि एकं प्रयोजनं। सः सन्दर्भः इदानीं पूर्णतया विचारितः। इतस्ततः वाक्यानां गतिः चिन्तिता खलु इदानीं। कथञ्चित् पूर्वपक्षः अदृढश्चेदपि सः सन्दर्भः विचारितः इदानीम् अनया रीत्या। एवं तत्र वाक्यानि यदा आगच्छन्ति तदानीम् उपनिषदि पश्यामः। असम्भवाच्च अनवस्थितेरसम्भवाच्च नेतरः। असम्भवाच्च तस्मिन् कुत्र छायात्मनः अत्र उपास्यत्वे, प्रतिबिम्बस्य उपास्यत्वे अत्र उच्यमानाः अनेके धर्माः तत्र न सम्भवन्ति। अमृतत्वादीनां गुणानां न छायात्मनि प्रतीतिः। अमृतत्वम् अभयत्वम् एतत् सर्वं छायात्मनि न सङ्गच्छते इति। पूर्वपक्षिणा किं कर्तव्यं ज्ञायते वा? पूर्वपक्षः यदा दृढीकर्तव्यः तर्हि बिम्बप्रतिबिम्बयोर् ऐक्यात् सङ्गच्छते इति वक्तव्यं। बिम्बप्रतिबिम्बयोर् ऐक्यं खलु सिद्धान्ते वर्तते। तर्हि बिम्बप्रतिबिम्बयोर् ऐक्यात् बिम्बस्य ये धर्माः प्रतिबिम्बे भवन्ति इति रीत्या योजनीयम् इति पूर्वपक्षः योजनीयः। परन्तु तत्सर्वं कथञ्चित् योजनमेव, वस्तुगत्या न सङ्गच्छते। तथा विज्ञानात्मनोपि, अस्तु जीवः गृह्यतामिति, विज्ञानात्मा गृह्यते चेदपि विज्ञानात्मनः अपि
साधारणे कृत्स्नशरीरेन्द्रियसम्बन्धे सति चक्षुष्येव अवस्थितत्वं वक्तुं न शक्यं। जीवात्मा सर्वशरीरेषु अवस्थितः, सर्वशरीरेषु शरीरे सर्वावच्छेदेन अवस्थितः किल। तर्हि चक्षुष्येव अवस्थितः इति चक्षुषः कोऽपि विशेषो नास्ति। ब्रह्मणस्तु व्यापिनः अपि इष्टः उपलब्ध्यर्थः हृदयादिदेशविशेषसम्बन्धः। तत्र ब्रह्मणोऽपि सर्वशरीरे अवस्थितत्वं तुल्यम् इति पूर्वपक्षिणा पृच्छ्येत, तदानीं वक्तव्यं सत्यं तुल्यं चेदपि उपासनार्थं स्थानविशेषनिर्देशः अत्र घटते। व्यापिनोऽपि इष्टः उपलब्ध्यर्थः हृदयादिदेशविशेषसम्बन्धः। परन्तु इदं जीवस्यापि तुल्यम् इति भाति। उपलब्ध्यर्थः देशविशेषसम्बन्धः ब्रह्मणः युज्यते इति कथं वक्तव्यं नाम, देशविशेषे तस्य उपदेशस्तु श्रुत्या ब्रह्मणः एव क्रियते, जीवस्य न। जीवस्य तु भवति देशविशेषे अवस्थानम् इत्येतत् भवेत्, उपलब्ध्यर्थं भवति वा? नास्ति इति भोः, नास्ति इत्येव नास्ति। यतः जीवस्य उपलब्धिः चक्षुरवच्छेदेनापि जीवः उपलभ्यते, श्रोत्रेन्द्रियादि सर्वेन्द्रियावच्छेदेनापि जीवः उपलभ्यते। जीवस्य उपलब्ध्यर्थं स्थानविशेषः परिकल्पनीयः इति नास्ति शरीरे। शरीरे यत्किञ्चिदवच्छेदेनापि जीवस्य उपलभ्यमानत्वात्। हस्ते वेदना वर्तते इति यदा उच्यते, हस्तावच्छेदेन जीवो नोपलभ्यते वा? मम वेदना अस्ति इत्येव खलु। हस्ते विद्यमानक्लेशः आत्मावच्छेदेन अनुभूयते, अथवा आत्मनि नैयायिकाः कथं वदन्ति, आत्मनि विद्यमानं सुखं वा दुःखं वा शरीरावच्छेदेन अनुभूयते इति वदन्ति ते। अस्माभिः किं वक्तव्यम् इत्युक्ते अन्तःकरणमपि तत्र अस्ति। शरीरे पादे वेदना अस्ति, हस्ते वेदना अस्ति इत्युक्ते उक्ते तत्र अन्तःकरणं सन्निहितं, जीवात्मा अपि सन्निहितः अन्तःकरणावच्छेदेन। अन्यथा तत्र विशिष्य तत्रैव सन्निधानं वक्तव्यम्, अन्यत्र नास्ति इति न। अन्यत्र नास्ति इति न वदामि, तत्र विशिष्य उपलब्धिर्वक्तव्या जीवात्मनः। तथा च विशिष्य उपलब्धिः कुत्रचित् इति नास्ति। जीवस्य विशिष्य उपलब्धिः शरीरे कुत्रचिदेव भवति इति नास्ति। शरीरे व्याप्य स्थितिर्भवतु, उपलब्धिः कुत्र? इदानीम् उपलब्धिश्चिन्त्यते, स्थितिर्न चिन्त्यते। स्थितिस्तु व्याप्य तिष्ठतु, उपलब्धिः कुत्र इत्युक्ते शरीरे यत्किञ्चित् प्रदेशावच्छेदेनापि जीवस्य उपलब्धिः भवति। ब्रह्मणस्तु तथा न। ब्रह्मणस्तु हृदयदेशः इत्येवं देशविशेषः श्रुत्या उपलब्ध्यर्थं निर्दिश्यते इत्यस्ति। स्थितिर्न उपलब्धिः, उपलब्धिविषये उच्यते, तद् श्रुत्या यथा निर्दिश्यते तथा स्वीकर्तव्यम्। उपलब्ध्यर्थं श्रुत्या निर्देशः क्रियते। इयं प्रत्यक्षसिद्धा उपलब्धिरित्यपि अहं न वदामि। हृदये ब्रह्म विशिष्य परमात्मा इति एवं नियन्ता अत्र हृदये प्रत्यक्षतः उपलभ्यते वा? प्रत्यक्षतः उपलब्धिर्न। अन्तर्यामित्वेन रूपेण अप्रत्यक्षः। जीवः तथा न। जीवः अहंत्वेन रूपेण प्रत्यक्षः। किं हृद्देशेऽपि उपलभ्यतां, पादे नोपलभ्यते वा? पर्याप्तं, तावदेव उक्तं। ब्रह्मणस्तु उपलब्धिर्नाम श्रुत्यादिना उपलब्धिः, परोक्षा एव। प्रत्यक्षोपलब्धिर्न वक्तव्या, परोक्षा उपलब्धिः वक्तव्या। तथा च सम्यक् जातम्, इयं युक्तिः सम्यक् जाता। ऐक्यमादाय खलु वक्तव्यम्, अनादाय वक्तुं न शक्यते। ब्रह्मणस्तु अनादाय एव स्वेन रूपेण एव वक्तुं शक्यते। ऐक्यमादाय इत्युक्ते पुनः जीवस्यैव तत् स्यात्, जीवस्य जीवत्वं नास्ति। अतः तथा मास्तु। ब्रह्मणस्तु व्यापिनोऽपि इष्टः उपलब्ध्यर्थः हृदयादिदेशविशेषसम्बद्धः समानश्च विज्ञानात्मन्यप्यमृतत्वादीनां गुणानाम् असम्बन्धः असम्भवः। अत्र असम्बन्धः इति पाठः दृश्यते, असम्भवः इति पाठान्तरम्।
अस्तु यद्यपि विज्ञानात्मा परमात्मनः अनन्य एव भवदुक्तरीत्या तथापि अविद्या इदं सर्वत्र स्मारयितव्यं खलु प्रत्यधिकरणं भाष्यकारैः स्मार्यते नाम पारमार्थिके अद्वैतसिद्धान्ते स्थिते सत्यपि एतादृश उपासनास्थलीयः व्यवहारः उपपादयितुं न शक्यते इति नास्ति इति मध्ये मध्ये स्मारयितुम् इदमुच्यते एवं भोः भवन्मते पारमार्थिकं खलु ब्रह्म जीवब्रह्मणोरैक्यं खलु अस्ति भोः सत्यं तथापि औपाधिकवेदमादा इदं मध्ये मध्ये स्मारणीयम् इति कृत्वा उच्यते एवं विस्मरणं मा भोजति नाम पारमार्थिक ऐक्ये स्थितेपि उपासनार्थः सर्वोऽप्ययं व्यवहारः सूपपादः इति कथनाय इदमुच्यते यद्यपि विज्ञानात्मा परमात्मनः अनन्य एव तथापि अविद्या कामकर्म कृतं तस्मिन् मर्त्यत्वम् अध्यारोपितं भयञ्च इति अमृतत्व अभयत्वे नोपपद्येते पश्यतु भवादृशानां इदानीमेव खलु अस्माकं सा शङ्का नासीत् भवतः शङ्का आसीत् खलु तदर्थमेव उक्तम् इयं मन्दशङ्का एव तथा न वक्तव्यम् अतः तदर्थमेव उच्यते यद्यपि विज्ञानात्मा परमात्मा एक एव तर्हि परमात्मनः अमृतत्वमस्ति अभयत्वमस्ति विज्ञानात्मनोपि भवति खलु इति सत्यं भवति न भवति इति न तथापि अविद्या कामकर्म कृतं तस्मिन् मर्त्यत्वम् अध्यारोपितं जीवः आनन्दस्वरूपो नास्ति वा तर्हि मम दुःखानुभवः कुतः दुःखम् आरोपितदुःखदशायां खलु संसारी इत्युच्यते दुःखादिवशादेव संसारी इत्युच्यते अतः अमृतत्व अभयत्वे नोपपद्येते अमृतत्व अभयत्वे जीवत्वेन रूपेण नोपपद्येते जैवेन रूपेण नोपपद्येते संयद्वामत्वादयश्च एतस्मिन् अनैश्वर्यादनुपपन्ना एव एतस्मिन् जीवे अनैश्वर्यात् अध्यारोपकृतम् अनैश्वर्यम् ईश्वरभेदः वर्तते इति कृत्वा एतेपि अनुपपन्ना एव अस्तु देवतात्मा स्वीक्रियताम् इत्युक्ते देवतात्मनस्तु रश्मिभिरेषः अस्मिन् प्रतिष्ठितः इति श्रुतेः यद्यपि चक्षुष्य अवस्थानं स्यात् देवतात्मा चक्षुष्य अवतिष्ठते इति सम्यक् सङ्गच्छते तथापि आत्मत्वं तावन्न सम्भवति पराग्रूपत्वात् इति कुतः इत्युक्ते अत्र आत्मपदं स्वरूपपरतया प्रयुक्तं स्वरूपमित्यर्थे प्रयुक्तं देवतात्मा अस्य स्वरूपं न भवति पराक्त्वात् प्रत्यक्तं न भवति आत्मपदं स्वरूपपरं यदा प्रयुज्यते तदा प्रत्यक्तं प्रवृत्तिनिमित्तं तस्य प्रत्यक्तं प्रवृत्तिनिमित्तीकृत्य स्वरूपम् इत्यर्थे आत्मपदं प्रयुज्यते चेतनत्वं पुरस्कृत्य अन्या शक्तिः इदानीं प्रत्यक्तं पुरस्कृत्य यदा स्वरूपमित्यर्थे आत्मपदं योजनीयं तर्हि तत् स्वस्यैव सम्भवति अन्यस्य न सम्भवति ब्रह्मणस्तु सम्भवति सर्वान्तरत्वात् यदा जीवोऽपि कोश एव इति उच्यते तस्याप्यान्तरः भवति परमात्मा इति कृत्वा सर्वान्तरत्वात् परमात्मनः प्रत्यक्त्वेन स्वरूपत्वं जीवस्य स्वरूपमेव तत् इति सङ्गच्छते देवतात्मा तु जीवस्य स्वरूपं न एवं खलु न आत्मभेदो नास्ति इत्युक्ते जीवात्मनः अन्येन जीवात्मना सह ऐक्यम् उच्यते वा तथा नापेक्षते खलु तर्हि अन्येन जीवात्मना सह ऐक्यं नास्ति वा इत्युक्ते अस्ति ब्राह्मेण रूपेण ऐक्यमस्ति केवलचिन्मात्ररूपेण चेत् आत्मभेदो नास्ति इत्येव इदानीम् अहं कश्चन विशिष्टो जीवः भवान् कश्चन अन्यः विशिष्टो जीवः आवयोः विशिष्टरूपेण ऐक्यम् इति वक्तुं शक्यते वा न शक्यते तद्वदेव देवतात्मना सह अपि देवतात्मा मम प्रत्यक्स्वरूपं न यथा भवान् मम प्रत्यक्स्वरूपं न तद्वत् देवतात्मा मम प्रत्यक्स्वरूपं न ब्रह्म चेत् प्रत्यक्स्वरूपम् इति वक्तुं शक्यते इति अभिप्रायः अमृतत्वादयोपि न सम्भवन्ति उत्पत्तिप्रलयश्रवणात्
स्वरूप अंतर्गतत्वं न भवति स्वरूप चक्षुषः नियामकं यद्यदस्ति तत्सर्वं चक्षुस्वरूपान्तर्गतम् इति किं प्रमाणं स्वरूप अन्तर्गतमिति मया नोच्यते स्वरूपं न भवति गोलकमपि स्वरूपं न भवति ब्रह्म तु चक्षुस्वरूपमिति नोक्तम् आत्मा इति पदं कस्य आत्मा तथा न वाक्यं पश्यतु वाक्यं किमस्ति तदेव पश्यतु तदा ज्ञायते स्पष्टीभवति य एषोक्षिणी पुरुषो दृश्यते एष आत्मा इत्यस्ति किल य एषो अक्षिणी पुरुषो दृश्यते सः पुरुषः अक्षिणी दृश्यमानः पुरुषः आत्मा इत्युक्ते स्वरूपपरः आत्मशब्दः यदा प्रयुज्यते तदा तव स्वरूपमिति योजनीयं स्वरूपं नाम मम स्वरूपमिति अक्षिणी पुरुषो यः दृश्यते सः मम स्वरूपम् इदानीं तदेव चक्षुषि पुरुषो दृश्यते मम स्वरूपं च देवतात्मा न देवतात्मा मम स्वरूपं न अवगतं खलु ब्रह्म इति उच्यते चेत् तत् मम स्वरूपं तत्त्वमसि इति श्रुतेः इति योजयितुं शक्यते अपि च उत्पत्तिप्रलयश्रवणात् अमृतत्वादयोपि देवतायाः न सम्भवन्ति देवतात्मनः यद्यपि स्वरूपेण उत्पत्तिप्रलयो न स्तः जन्मविनाशो न स्तः यथा अस्माकमपि परन्तु शरीरविशिष्टरूपेण उत्पत्तिप्रलयौ स्तः तद्वत् तस्मात् देवतात्मा इति पक्षोपि न सङ्गच्छति अमरत्वमपि देवानां चिरकालावस्थानापेक्षां देवानाम् अमृतत्वमस्ति अमरत्वमस्ति इत्युक्ते मुख्यम् अमरत्वं नास्ति आपेक्षिकं चिरकालं तत्र भवन्ति इत्येव अभिप्रायः ऐश्वर्यमपि परमेश्वरायत्वं न स्वाभाविकम् ऐश्वर्यं नास्ति परमेश्वराधीनम् ऐश्वर्यमेव वर्तते कुत्र कथं ज्ञायते भीषास्माद् वातः पवते भीषोदेति सूर्यः भीषास्माद् अग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चमः इति मन्त्रवर्णात् प्रसिद्धम् इदं परमेश्वराधीनमेव इदम् अत्र कथं ज्ञायते भीषास्माद् वातः पवते भीषोदेति सूर्यः एते सर्वे लोकस्य अनुग्राहकाः पदार्थाः ते लोकानुग्रहं कुर्वन्ति इत्युक्ते परमेश्वर अधीनत्वात् कुर्वन्ति इत्येव अन्यथा न कुर्युः इत्येव तद्भयादेव सूर्यः तपति सूर्यः प्रकाशते उदेति इत्येव एवं खलु किम् एकं सुभाषितं वर्तते खलु परोपकारार्थम् इदं शरीरम् इत्यत्र परोपकारार्थं नद्यः वहन्ति नद्यः फलन्ति वृक्षाः इति आगच्छति परोपकारार्थमेव इति किमपि नास्ति परमेश्वरभयात् इति उच्यते अन्यः तस्य नियामकः अस्ति सः कारयति तदा परोपकारं करिष्यामि इति नास्ति प्रतीतिमात्रेण सुभाषितानि भवन्ति ज्ञायते खलु प्रतीतिमात्रेण भवन्ति कवयः लिखन्ति अस्तु तस्मात् परमेश्वर एव अक्षिस्थानः प्रत्येतव्यः अस्मिश्च पक्षे दृश्यते अस्मिश्च पक्षे परमेश्वरपक्षे सिद्धान्तपक्षे दृश्यते इति अनुपपन्नम् अयमेव एकः क्लेशः इदं पूर्वपक्षिणाम् अनुकूलं कथञ्चित् पुरतः एकम् उपस्थापयतु तथापि दृश्यते खलु प्रतिबिम्बः अतः किं कर्तव्यम् अस्मिश्च पक्षे दृश्यते इति प्रसिद्धवदुपादानं शास्त्राद्यपेक्षं शास्त्रेण दृश्यते इति योजनीयम् अक्षिणी पुरुषो दृश्यते इत्युक्ते शास्त्रेण दृश्यते शास्त्रेण ज्ञायते इति अर्थः शाब्दबोध एव अत्र प्रत्यक्षज्ञानं न शास्त्रेण ज्ञायते इत्युक्ते शाब्दबोधो जायते इति एवञ्च शाब्दबोधविषयतया अवगम्यते शास्त्रेण उपदिश्यमानं प्रतीयते इत्यर्थः शास्त्राद्यपेक्षं विद्वद्विषयम् अथवा रीत्यन्तरं विद्वद्विषयम् उच्यतां यथा अन्तरादित्ये हिरण्मयपुरुषो दृश्यते इत्यत्र उपासकेन दृश्यते इत्यर्थः उपासकेन
उपास्य साक्षात्कारनियमो वर्तते इत्युक्तं किल उपास्य साक्षात्कारनियमो वर्तते ब्रह्मोपासनेषु उपास्य साक्षात्कारनियमो वर्तते इत्यस्ति तर्हि उपासकेन उपास्यं साक्षात् क्रियते तद् इदमपि वक्तव्यम् उपास्यस्य साक्षात्कारः उपासनं सफलं जातम् इत्यस्य नियामकः इत्युक्ते सूचकः इदमपि अस्ति उपासनं सफलं जातं मम इत्यस्य सूचकः उपास्य साक्षात्कारः लोकान्तरगतेः प्रागेव इदं तत्र सूचितं कुत्र इत्युक्ते शाण्डिल्यविद्या पठिता खलु सर्वं खल्विदं ब्रह्म इति अधिकरणं समाप्तं खलु तत्र स क्रतुं कुर्वीत मनोमयः प्राणशरीरो भारूपः इत्यादि वाक्यम् उक्त्वा यस्य स्याद् अद्धा न विचिकित्सा अस्ति स क्रतुं कुर्वीत तस्य वाक्यस्य परिसमाप्तिरासीत् यस्य उपासकस्य विचिकित्सा नास्ति सः क्रतुं कुर्वीत कुत्र विचिकित्सा नास्ति इतः प्रेत्य एवम् अभिसम्भविता अस्मि इत्यत्र विचिकित्सा नास्ति इदम् उपास्यं स्वरूपम् अहं प्राप्स्यामि उपास्यम् आकारविशेषम् अहं प्राप्स्यामि इत्यस्मिन् विषये यस्य विचिकित्सा नास्ति अद्धा इति आश्चर्यपरम् अव्ययम् अद्धा यस्य इदमेव स्वरूपम् अहं प्राप्स्यामि इत्यत्र विचिकित्सा नास्ति विचिकित्सां विना सः क्रतुं कुर्वीत अस्य अर्थः कः इत्युक्ते यः सः साक्षात्कारं प्राप्नोति तादृशस्वरूपेण स्वस्वरूपं साक्षात् करोति साक्षात्कारे जाते तत् फलं भविष्यति न वा इति सन्देहो न भवति किल अतः न तथा न उपासकेन साक्षात् क्रियते इति न तथा नास्ति छायात्मा इति पक्षे छायात्मा उपासकेनैव साक्षात् क्रियते इति न सर्वैरपि साक्षात् क्रियते तथा उपासकेन साक्षात् क्रियते इति स्वीकारे छायात्मा इति पक्षः नागच्छति उपासकेनैव सः साक्षात् क्रियते वा सर्वैरपि साक्षात् क्रियते अत्र उपासकेन विद्वद्विषयम् इत्यस्य अर्थः कः उपासकेन साक्षात् क्रियते उपासकेनापि कदा उपासनफलत्वेन साक्षात् क्रियते उपासनफलप्राप्तेः पूर्वं साक्षात्कारविशेषः अत्र उक्तः साक्षात्कारः दर्शनं तस्य उपास्य स्वरूपस्य दर्शनं भवति कामिनी साक्षात्कारन्यायेन वासनाविशेषवशात् वासनाप्राचुर्येण अदृष्टवशात् च तदेव फलमिति न आम् फलं तु तन्न तेन फलं भवति इति सूच्यते इति न तथा न उक्तं तत्र किमुक्तम् एवं साक्षात्कारो भवति किल मध्ये भवति फलप्राप्तेः पूर्वं भवति तस्मात् अत्र श्रद्धया कर्तव्यमिति उपासनं निश्चयेन फलं भविष्यति इति मत्वा एव कर्तव्यम् अन्यथा फलं न भवति श्रद्धायाः कर्माङ्गत्वं सूच्यते तावदेव विद्वद्विषयं विद्वान् साक्षात्कारं प्राप्नोति फलप्राप्तेः पूर्वम् अत एव तत्र पुराणकथासु साक्षात्कारः इति उच्यते भगवान् आगतः इति एवं ध्रुवादिना तादृशकथानामपि स्वारस्यं शास्त्रीयं वक्तुं शक्यते तत् कथामुखेन प्रतिपाद्यते तावदेव कथामुखेन तत् प्रतिपाद्यते तावदेव सूचकः इत्येव प्ररोचनार्थमिति व्याख्येयम् इति वा व्याख्येयं दृश्यते इति रीतिद्वयम् उक्तं शास्त्रेण अवगम्यते इति एकः अर्थः अथवा उपासकेन साक्षात् क्रियते इति अपरः अर्थः अतः प्ररोचनार्थम् अर्थवादमात्रम् उत्साहवर्धनाय दृश्यते इति उक्तम् इति वा वक्तव्यम् इति व्याख्येयम् अस्तु